श्री विश्वकर्माष्टकम् आदिरूपं नमस्तुभ्यं पितामह विराटाख्य नमस्तुभ्यं विश्वकर्मन् नमो नमः आकृतिकल्पनानाथ स्त्रीनेत्रीज्ञाननायकः सर्वसिद्धिप्रदाता त्वं विश्वकर्मन् नमो नमः पुस्तकं ज्ञानसूत्रं च कम्बीसूत्रं कमण्डलुं घृत्वा संमोहनं देव विश्वकर्मन् नमो नमः विश्वात्मा भूतरूपेण नानाकष्टसंहारक तारकानादिसंहार विश्वकर्मन् नमो नमः ब्रह्माण्डखिलदेवानां स्थानं स्वर्भूतलं तलं लीलया रचितं येन विश्वरूपाय ते नमः विश्वव्यापन्नमस्तुभ्यं त्र्यम्बकं हंसवाहनं सर्वक्षेत्रनिवासाख्यं विश्वकर्मन् नमो नमः निराभासाय नित्याय सत्यज्ञानान्तरात्मने विशुद्धाय विदुराय विश्वकर्मन् नमो नमः नमो वेदान्तवेद्याय वेदमूलनिवासिने नमो विविक्तचेष्टाय विश्वकर्मन् नमो नमः यो नरः पठते नित्यं विश्वकर्माष्टकमिदं धनं धर्मं च पुत्रश्च लभेदान्ते परागतिम्। श्रीगजेन्द्रमोक्ष श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं। गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम् यः स्वात्ममिदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्विरोहितम् अविद्रदिक्साक्षुभूयं तदीक्षते स आत्ममूलोऽवतमात्परात्परः कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीदगहनं गभीरं यस्तस्य पारे विविराजते विभुः न यस्य देवारिषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटश्चाकृतिभिर्व्यचेष्टतो दुरत्ययानुक्रमणः समावतु दृग्दिक्षयो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यस्य न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवायः स्वमायया तान्यनुकालमृक्षते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपक्षिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वाङ्गमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणारडिच्छन्नचिदुष्मपाय तक्षोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि
मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो ललाय स्वांसेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मातजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यन्धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किन्त्वाशिशोराप्त्यपि देहमव्यं करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परमं परेश मध्यात्ममाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर अनन्तमद्यां परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन फल्ग्वाच कलया कृतः यथार्चिसोग्रः सवितुर्गभस्थयो निर्यान्ति सन्न्यासकृतः स्वरोचिषः तथा यतोऽहं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यङ् न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्या इच्छामि कालेन न यश्च विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मामनजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्यवर्मणे नायं वेद स्वमात्मानं यक्षक्त्याहं धिया हतं तं दुरात्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् श्रीशुकदेव उवाच गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिधाभिमानः नैते यदोपशस्त्रिपुनिर्खिलात्मकत्वात् तत्राखिलामर्मयो हरिराविराशित तं दद्वदार्पमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयः सह संस्तुवद्भिः छन्दोमयेन गरुणेन समूह्यमान चक्रायुधोऽभ्यगमदास्तु यतो गजेन्द्रः सोऽन्तस्य रुबलेन गृहीत आर्तो दृष्ट्वा गुरुत्वमतिहरिं ख उपात्मचक्रम् उच्छिप्य साम्बुजकरं गिरमाह कृच्छा नारायणाखिलगुरो भगवन्नमस्ते तं विच्छपीडितमजः सहसावतीर्य सग्राहमासु सरसः कृपजोज्वहार ग्रहाद्विपाटितमुखादरिणां गजेन्द्रं सम्पश्यतां हरिरमुमुच दुस्त्रियणाम् इति श्रीगजेन्द्रमोक्षम्। श्रीव्यासकृतपितृस्तोत्रम्। जाबालिरुवाच गुरून् वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यञ्च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुः ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः पत्न्यः पितामहादीनां
तथैव गुरुवः स्मृतः। एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते। यत्नातु पितरं यस्तु क्रियत्पुण्यं च कारयेत् स तप्तपुण्यफलं कोटि गुणमाप्नोत्यसंशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवं येन तुष्टाव पितरं सतम्। श्रीरुचिकृतपितृस्तोत्रम्। रुचिरुवाच अर्चितानाममूर्तानां पितॄणां दिव्यतेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तां नमस्यामि कामदां। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा ता नमस्याम्यहं सर्वान् पितॄनप्सु दधावपि। नक्षत्राणां ग्रहाणां च वायज्ञोर्नभसस्तथा द्यावा पृथिव्योस्तथा ता नमस्यामि कृताञ्जलि। देवर्षीणां जनिन्त्रीश्च सर्वलोकनमस्कृताम् अक्षयस्य सदा दात्रीं नमस्याहं कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारानपि त्रिगणान् योगमूर्तिधरास्तथा नमस्यामि सदा सोमं पितरं जागतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि प्रीतानहम्। अग्निसोममयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यः यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुजः। श्रीब्रह्माकृतं पितृस्तोत्रम्। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधक्षम्मिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं ये लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थं स्नानं तपोहोम जयादितस्य दर्शनं महागुरोश्च गुरुवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तत्त्वान् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञता दिवाञ्छितं। नानापकर्मं कृत्यापि यस्तोति पितरं सुतः स ध्रुवं प्रतिधायैव प्रायश्चितं सुखी भवेत्। पितुः प्रीतिकरो नित्यं
सर्वकर्माण्यथार्हति इति ब्रह्माकृतं पितृस्तोत्रं सम्पूर्णम्। स्वधास्तोत्रम्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नाये भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेच्छाद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् स्वाध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्यां त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्रिदेवी च श्राद्धादीनां फलप्रदा। बहिर्गच्छ मन्मनसः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भावस्थिरो भावः सृष्टो च प्रलये तव। ॐ स्वस्तिश्च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्देवे षट्प्रशस्ताश्च कर्मिणां पुरासिस्त्वं स्वधा गोपी गोलोके राधिका सखी। घृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता इत्येव मुक्ताश ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा प्रीतिभ्यः प्रददौ तामेव कमलाननां। तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता। स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। इति ब्रह्मवैवर्तमहापुराणे प्रकृतिखण्डे ब्रह्माकृतं स्वधास्तोत्रं सम्पूर्णम्। ॐ पितृभ्यो नमः। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेत् नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्वेवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेच्छाद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्वेवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभे साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्यां त्वां द्विजजीवनरूपिणी श्राद्धाधिष्ठात्रिदेवी च श्राद्धां दीनां फलप्रदा। बहिर्गच्छ मन्मनसः पितॄणां तुष्टिहेतवे सम्प्रियते द्विजातीनां गृहीणां वृद्धिहेतवे। नित्यां त्वा नित्यस्वरूपासि गुणारूपासि सुव्रते आविर्भावस्थिरो भावः सृष्टो च प्रलये तव। ॐ स्वस्तिश्च नमः स्वाहा स्वधा त्वां दक्षिणा तथा निरूपिताश्चतुर्देवे षट्प्रशस्ताश्च कर्मिणां पुरासि त्वां स्वधा गोपी गोलोके राधिका सखी। घृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता इत्येव मुक्त्वा स ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा सर्विर्बभूवः
तथा प्रीतिभ्य प्रददो तामेव कमलाननां तां सम्प्राप्य यजुस्ते च पितरश्च प्रहर्षिताः। श्रीविश्वकर्माष्टकम्। आदिरूपं नमस्तुभ्यं नमस्तुभ्यं पितामह विराटाख्य नमस्तुभ्यं विश्वकर्मन् नमो नमः। आकृतिकल्पनानाथ स्त्रीनेत्रीज्ञाननायकः सर्वसिद्धिप्रदाता त्वं विश्वकर्मन् नमो नमः। पुस्तकं ज्ञानसूत्रं च कम्बिसूत्रं कमण्डलुं घृत्वा संमोहनं देव विश्वकर्मन् नमो नमः। विश्वात्मा भूतरूपेण नानाकष्टसंहारक तारकानादिसंहार विश्वकर्मन् नमो नमः। ब्रह्माण्डखिलदेवानां स्थानं स्वर्भूतलं तलं लीलया रचितं येन विश्वरूपाय ते नमः। विश्वव्यापन्नमस्तुभ्यं त्र्यम्बकं हंसवाहनं सर्वक्षेत्रनिवासाख्यं विश्वकर्मन् नमो नमः। निराभासाय नित्याय सत्यज्ञानान्तरात्मने विशुद्धाय विदुराय विश्वकर्मन् नमो नमः। नमो वेदान्तवेद्याय वेदमूलनिवासिने नमो विविक्तचेष्टाय विश्वकर्मन् नमो नमः। यो नरः पठते नित्यं विश्वकर्माष्टकमिदं धनं धर्मं च पुत्रश्च लभेदान्ते परागतिम्। श्रीगजेन्द्रमोक्ष। श्रीशुक उवाच। एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम्। गजेन्द्र उवाच। ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम्। यः स्वात्ममिदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्विरोहितम् अविद्रदिक्साक्षुभूयं तदीक्षते स आत्ममूलोऽवतमात्परात्परः। कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीदगहनं गभीरं यस्तस्य पारे विविराजते विभुः। न यस्य देवारिषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुं। यथा नटश्चाकृतिभिर्व्यचेष्टतो दुरत्ययानुक्रमणः समावतु। दृग्दिक्षयो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणं वने भूतात्मभूता सुहृदः समे गतिः। न विद्यते यस्य न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवायः स्वमायया तान्यनुकालमृक्षते। तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपक्षिता। नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः। सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः। नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वाङ्गमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणारडिच्छन्नचिदुष्मपाय
तक्षोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि माद्रिक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो ललाय स्वांसेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मातजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यन्धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किन्त्वाशिशोराप्त्यपि देहमव्यं करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परमं परेश मध्यात्ममाध्यात्मितयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर अनन्तमद्यां परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन फल्ग्वाच कलया कृतः यथार्चिसोग्रः सवितुर्गभस्थयो निर्यान्ति सन्न्यासकृतः स्वरोचिषः तथा यतोऽहं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यङ् न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्या इच्छामि कालेन न यश्च विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मामनजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्यवर्मणे नायं वेद स्वमात्मानं यक्षक्त्याहं धिया हतं तं दुरात्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् श्रीशुकदेव उवाच गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिधाभिमानः नैते यदोपशस्त्रिपुनिर्खिलात्मकत्वात् तत्राखिलामर्मयो हरिराविराशित तं दद्वदार्पमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयः सह संस्तुवद्भिः छन्दोमयेन गरुडेन समूह्यमान चक्रायुधोऽभ्यगमदास्तु यतो गजेन्द्रः सोऽन्तस्य रुबलेन गृहीत आर्तो दृष्ट्वा गुरुत्वमतिहरिं ख उपात्मचक्रम् उच्छिप्य साम्बुजकरं गिरमाह कृच्छा नारायणाखिलगुरो भगवन्नमस्ते तं विच्छपीडितमजः सहसावतीर्य सग्राहमासु सरसः कृपजोज्वहार ग्रहाद्विपाटितमुखादरिणां गजेन्द्रं सम्पश्यतां हरिरमुमुच दुस्त्रियणाम् इति श्रीगजेन्द्रमोक्षम्। श्रीव्यासकृतपितृस्तोत्रम्। जाबालिरुवाच गुरून्वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यञ्च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पिन्तु ज्येष्ठः कनिष्ठश्च
भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते यत्नातु पितरं यस्तु क्रियत्पुण्यं च कारयेत् स तप्तपुण्यफलं कोटि गुणमाप्नोत्यसंशयः शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवं येन तुष्टाव पितरं सतम् श्रीरुचिकृतपितृस्तोत्रम् रुचिरुवाच अर्चितानाममूर्तानां पितॄणां दिव्यतेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तां नमस्यामि कामदां मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा ता नमस्याम्यहं सर्वान् पितॄनप्सु दधावपि नक्षत्राणां ग्रहाणां च वायज्ञोर्नभसस्तथा द्यावा पृथिव्योस्तथा ता नमस्यामि कृताञ्जलि देवर्षीणां जनिन्त्रिश्च सर्वलोकनमस्कृताम् अक्षयस्य सदा दात्रीं नमस्याहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारानपि त्रिगणान् योगमूर्तिधरास्तथा नमस्यामि सदा सोमं पितरं जागतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि प्रीतानहम् अग्निसोममयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यः यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। श्रीब्रह्माकृतं पितृस्तोत्रम् ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधक्षम्मिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं ये लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थं स्नानं तपोहोम जयादितस्य दर्शनं महागुरोश्च गुरुवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तत्त्वान् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञता दिवाञ्छितं नानापकर्मं कृत्यापि
यस्तोति पितरं सुतः स ध्रुवं प्रतिधायैव प्रायश्चितं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। इति ब्रह्माकृतं पितृस्तोत्रं सम्पूर्णम्। स्वधास्तोत्रम्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नाये भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेच्छाद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् स्वाध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्यां त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री च श्राद्धादीनां फलप्रदा। बहिर्गच्छ मन्मनसः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भावस्थिरो भावः सृष्टो च प्रलये तव। ॐ स्वस्तिश्च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्देवे षट्प्रशस्ताश्च कर्मिणां पुरासिस्त्वं स्वधा गोपी गोलोके राधिका सखी। घृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। इत्येव मुक्ताश ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा प्रीतिभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता। स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। इति ब्रह्मवैवर्तमहापुराणे प्रकृतिखण्डे ब्रह्माकृतं स्वधास्तोत्रं सम्पूर्णम्। ॐ पितृभ्यो नमः। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्रायी भवे नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्वेवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेच्छाद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्वेवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभे साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्यां त्वां द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री च श्राद्धां दीनां फलप्रदा। बहिर्गच्छ मन्मनसः पितॄणां तुष्टिहेतवे सम्प्रियते द्विजातीनां गृहीणां वृद्धिहेतवे। नित्यां त्वा नित्यस्वरूपासि गुणारूपासि सुव्रते आविर्भावस्थिरो भावः सृष्टो च प्रलये तव। ॐ स्वस्तिश्च नमः स्वाहा स्वधा त्वां दक्षिणा तथा निरूपिताश्चतुर्देवे षट्प्रशस्ताश्च कर्मिणां पुरासि त्वां स्वधा गोपी गोलोके राधिका सखी। घृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता।
इत्येव मुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा सर्विर्बभूवः तथा प्रीतिभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य यजुस्ते च पितरश्च प्रहर्षिताः। श्रीविश्वकर्माष्टकम्। आदिरूपं नमस्तुभ्यं पितामह विराटाख्य नमस्तुभ्यं विश्वकर्मन् नमो नमः। आकृतिकल्पनानाथ स्त्रीनेत्रीज्ञाननायकः सर्वसिद्धिप्रदाता त्वं विश्वकर्मन् नमो नमः। पुस्तकं ज्ञानसूत्रं च कम्बिसूत्रं कमण्डलुं घृत्वा संमोहनं देव विश्वकर्मन् नमो नमः। विश्वात्मा भूतरूपेण नानाकष्टसंहारक तारकानादिसंहार विश्वकर्मन् नमो नमः। ब्रह्माण्डखिलदेवानां स्थानं स्वर्भूतलं तलं लीलया रचितं येन विश्वरूपाय ते नमः। विश्वव्यापन्नमस्तुभ्यं त्र्यम्बकं हंसवाहनं सर्वक्षेत्रनिवासाख्यं विश्वकर्मन् नमो नमः। निराभासाय नित्याय सत्यज्ञानान्तरात्मने विशुद्धाय विदुराय विश्वकर्मन् नमो नमः। नमो वेदान्तवेद्याय वेदमूलनिवासिने नमो विविक्तचेष्टाय विश्वकर्मन् नमो नमः। यो नरः पठते नित्यं विश्वकर्माष्टकमिदं धनं धर्मं च पुत्रश्च लभेदान्ते परागतिम्। श्रीगजेन्द्रमोक्ष। श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं। गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम् यः स्वात्ममिदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्विरोहितम् अविद्रदिक्साक्षुभूयं तदीक्षते स आत्ममूलोऽवतमात्परात्परः कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीदगहनं गभीरं यस्तस्य पारे विविराजते विभुः न यस्य देवारिषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटश्चाकृतिभिर्व्यचेष्टतो दुरत्ययानुक्रमणः समावतु दृग्दिक्षयो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यस्य न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवायः स्वमायया तान्यनुकालमृक्षते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपक्षिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय
निष्कारणायाद्भुतकारणाय सर्वाङ्गमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणारडिच्छन्नचिदुष्मपाय तक्षोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि माद्रिक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो ललाय स्वांसेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मातजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यन्धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किन्त्वाशिशोराप्त्यपि देहमव्यं करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परमं परेश मध्यात्ममाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर अनन्तमद्यां परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन फल्ग्वाच कलया कृतः यथार्चिसोग्रः सवितुर्गभस्थयो निर्यान्ति सन्न्यासकृतः स्वरोचिषः तथा यतोऽहं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यङ् न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्या इच्छामि कालेन न यश्च विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मामनजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्यवर्मणे नायं वेद स्वमात्मानं यक्षक्त्याहं धिया हतं तं दुरात्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् श्रीशुकदेव उवाच गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिधाभिमानः नैते यदोपशस्त्रिपुनिर्खिलात्मकत्वात् तत्राखिलामर्मयो हरिराविराशित तं दद्वदार्पमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयः सह संस्तुवद्भिः छन्दोमयेन गरुणेन समूह्यमान चक्रायुधोऽभ्यगमदास्तु यतो गजेन्द्रः सोऽन्तस्य रुबलेन गृहीत आर्तो दृष्ट्वा गुरुत्वमतिहरिं ख उपात्मचक्रम् उच्छिप्य साम्बुजकरं गिरमाह कृच्छा नारायणाखिलगुरो भगवन्नमस्ते तं विच्छपीडितमजः सहसावतीर्य सग्राहमासु सरसः कृपजोज्वहार ग्रहाद्विपाटितमुखादरिणां गजेन्द्रं सम्पश्यतां हरिरमुमुच दुस्त्रियणाम् इति श्रीगजेन्द्रमोक्षम्। श्रीव्यासकृतपितृस्तोत्रम्। जाबालिरुवाच गुरुन्वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यञ्च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान्
ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुः ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते यत्नातु पितरं यस्तु क्रियत्पुण्यं च कारयेत् स तप्तपुण्यफलं कोटि गुणमाप्नोत्यसंशयः शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवं येन तुष्टाव पितरं सतम् श्रीरुचिकृतपितृस्तोत्रम् रुचिरुवाच अर्चितानाममूर्तानां पितॄणां दिव्यतेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तां नमस्यामि कामदां मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा ता नमस्याम्यहं सर्वान् पितॄनप्सु दधावपि नक्षत्राणां ग्रहाणां च वायज्ञोर्नभसस्तथा द्यावा पृथिव्योस्तथा ता नमस्यामि कृताञ्जलि देवर्षीणां जनिन्त्रिश्च सर्वलोकनमस्कृताम् अक्षयस्य सदा दात्रीं नमस्याहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि सदा सोमं पितरं जागतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि प्रीतानहम् अग्निसोममयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यः यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः श्रीब्रह्माकृतं पितृस्तोत्रम् ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधक्षम्मिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं ये लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थं स्नानं तपोहोम जयादितस्य दर्शनं महागुरोश्च गुरुवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तत्त्वान् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात्
पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितम् नानापकर्मं कृत्यापि यस्तोति पितरं सुतः स ध्रुवं प्रतिधायैव प्रायश्चितं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति इति ब्रह्माकृतं पितृस्तोत्रं सम्पूर्णम्। स्वधास्तोत्रम्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नाये भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदि वा रत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेच्छाद्धशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् स्वाध्वीं पुत्रं गुणान्वितं पितॄणां प्राणतुल्यां त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्रिदेवी च श्राद्धादीनां फलप्रदा बहिर्गच्छ मन्मनसः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भावस्थिरो भावः सृष्टो च प्रलये तव ॐ स्वस्तिश्च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्देवे षट्प्रशस्ताश्च कर्मिणां पुरासिस्त्वं स्वधा गोपी गोलोके राधिका सखी घृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता इत्येव मुक्ताश ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा प्रीतिभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत् इति ब्रह्मवैवर्तमहापुराणे प्रकृतिखण्डे ब्रह्माकृतं स्वधास्तोत्रं सम्पूर्णम्। ॐ पितृभ्यो नमः। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्रायी भवे नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत् स्वधा स्वधा स्वधेत्वेवं यदि वा रत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेच्छाद्धशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधेत्वेवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभे साध्वीं पुत्रं गुणान्वितं पितॄणां प्राणतुल्यां त्वां द्विजजीवनरूपिणी श्राद्धाधिष्ठात्रिदेवी च श्राद्धां दीनां फलप्रदा बहिर्गच्छ मन्मनसः पितॄणां तुष्टिहेतवे सम्प्रियते द्विजातीनां गृहीणां वृद्धिहेतवे नित्यां त्वा नित्यस्वरूपासि गुणारूपासि सुव्रते आविर्भावस्थिरो भावः सृष्टो च प्रलये तव ॐ स्वस्तिश्च नमः स्वाहा स्वधा त्वां दक्षिणा तथा निरूपिताश्चतुर्देवे षट्प्रशस्ताश्च कर्मिणां
पुरासि त्वां स्वधा गोपी गोलोके राधिका सखी घृतो रसस्वधात्मानं कृतं तेन स्वधा स्मृता इत्येव मुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा सर्विर्बभूवः तथा प्रीतिभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य यजुस्ते च पितरश्च प्रहर्षिताः।